ओम एतावानुष्य महिमातो जायाश्च पूरुकः पादोश्च विद्वा भूतानि त्रिपादस्यामृतं दिवि ओम ओर्घ च मे सोनिता च मे वय च मे रस च मे घृतं च मे मधु च मे च मे जेत्रं च मोद्विद्यं च मे जग्नेन कल्पन्तम् ओम रहि च मे माघा च मे तिला च मे मुद्गा च मे गल्वा च मे प्रियंग च मे निवरा च मे गोधूमा च मे मसुरा च मे जग्नेन कल्पन्तम् ओम शुद्धबालः सर्वशुद्धबालो मणिवा श्वेता श्वेताक्षो रुणते रुद्राय वसुपतये कर्णाजामावृत्ता रुद्रानभो रूपः पार्जन्यः ओम नमः संभवाय ओम रहि च मे माघा च मे तिला च मे मुद्गा च मे गल्वा च मे प्रियंग च मे निवरा च मे गोधूमा च मे मसुरा च मे जग्नेन कल्पन्तम् ओम मोघतिः प्रतिमा तद्वं मुखवतिः प्रशोभरी वासध्वरी विरुधः पाणिकपादृदलं त्रिगुणाकारं त्रिनेत्रं त्रायुधं त्रिजन्मवापसंहारम् एकविल्वं शिवार्पणम्।